नमस्कार। प्लीज सब्सक्राइब करो और बेल आइकन घंटी सुना दबाओ। स्वस्ति वाचन। स्वस्ति न इन्द्रो वृद्धसर्वाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति न तारक्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु प्रिकदस्वामरुतः प्रश्निमातरः शुभञ्जावानो विदथे खुजमयः अग्निर्जिह्वा मनवः सूरचक्षसो विश्वेनो देवा अवशागमन्निह भद्रं कर्णेभिः श्रीरुयामदेवा भद्रं पश्येमाक्षभिर्जत्राः स्त्रीरैरङ्गैस्तुष्टुवाग्वं सस्तनो बिर्वशेमहि वहितं जदायुः शतमेनुसरदो अन्तिदेवा यत्र नश्चक्राजरसन्तनो नाम पुत्रासो जत्र पितरो भवन्ति मानो मद्यारीरिकतन्युर्गन्तोः अदितिर्द्योत्रदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्च जना अदितिर्जातमदितिर्ज नित्वम् द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरुः सन्नः कुरुः प्रजाभ्यो भयन्नः पशुभ्यः हरिः ओम्।